श्रीगुरुभ्यो नमः हरिः ॐ आगमार्थं तु देवानाङ्गमनार्थं तु रक्षतां कुरु घण्टार्वन्नित्यं देवताह्वाललाञ्छनम् एधरक्षोहर श्रीमान् गुरुवादवनादनः अनेन घण्टामभ्यर्थवादयेत्तामनोहरं देहो देवालयः प्रोक्तो दिवो देवस्ताकः विजयज्ञानन्माद्यं सोऽहं भावेन पूरयेत् उत्तप्तोज्ज्वलकाञ्चनेन रचितं तुङ्गाङ्गरङ्गस्थलं शुद्धस्फाटिकभित्तिका विलसते स्तम्भैश्चैवीश्वैः द्वारीश्चामररत्नाजखचितैः शोभाभिमण्डितैः तत्राज्ञैरविचित्रशङ्खधवली प्रोद्भासते स्वस्तिकैः मुक्ताजालविलम्ब्रमण्टमयुते विचित्रैश्च सौपानकैः नानारत्नविरम्बितैश्च कलशैरत्यन्तशोभावकं माणिक्योज्ज्वलदीपदीप्तिरचितैः लक्ष्मीविलासात्पदं ध्यायैर्मण्टपवर्तनेषु कलशैः एवमिदं साधकः मण्टपं ध्यात्वा द्वारपालकपूजां करिष्ये। ओं पूर्वद्वारे द्वारश्री नमः धात्रैर्मविधात्रे नमः दक्षिणद्वारे द्वारश्री नमः चन्दाय नमः प्रचण्डाय नमः पश्चिमद्वारे द्वारश्री नमः जजाय नमः विजयाय नमः उत्तरद्वारे द्वारश्री नमः शङ्खनिधये नमः पुष्पनिधये नमः द्वारपालकपूजां समर्पयामि। ओं ह्रीं परमात्माद्यशेष गुरुपारम्यक्रमेण स्वगुरुपादाम्बुजं यावत्तावत् प्रणौमि आसनं तस्य पृथिव्याः मेरुपृष्ठऋषिः सुतलं छन्दः पूर्वो देवता आधारशक्तिकमलासाय नमः पृथ्वीत्वया धृता लोका देवीत्वं विष्णुना धृता पंचधारयमान देवी पवित्रं गुरुटासनं कूर्मासनाय नमः अपसर्पन्तु ते भूता ये भूता भूमि संस्थिताः ये भूता विघ्नकर्तारस्तेन सन्दर्भाजना तीक्ष्णतमश्रमः आकाजाकृत्वान्तदहनोपमा भैरवाय नमस्तुभ्यमनुज्ञां धातुमर्हसि अपक्रामन्तु भूताद्या सर्वे ते भूमिभारकाः सर्वेषां विरोधेन ब्रह्मकं वसुमारभे। ओं शं लं लं यं अस्त्राय भट ओं गुरुभ्यो नमः गङ्गणपतये नमः दुर्गायीमाक्षं क्षेत्रपालानमसं सरस्वती नमः परमात्मने नमः प्रणवस्य परब्रह्म ऋषिः देवी गायत्री छन्दः परब्रह्म परमात्मा देवता प्राणायामे विनियोगः ओं भूः ओं भुवः ओं सुवः ओं महः ओं जनः ओं तपः ओं सत्यम्। ओमापो ज्योतिर्हों ब्रह्मभूर्भुवस्वरों ओं नमो नारायणाय गंगाद्या सर्वतीर्थाः सन्निहिताः सन्तु श्रीगंगे श्रीभागीरथी तच्छञ्जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये स्वस्तिरस्वनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्दिगातु भेषजं तन्नोऽस्तु द्विपदे शञ्चतुष्पदे ओं शान्तिः शान्तिः शान्तिः। आत्मशरीरशुद्धिरस्तु गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु कलशदेवताभ्योर्मः ध्यान आवाहनादि षोडशोपचारपूजा समर्पयामि। नित्यानन्दं परमसुखं केवलं ज्ञानमूर्तिं विश्वातीतं त्रिगुणरहितं सद्गुरुं नमामि। अच्युतोऽहमनन्दोऽहं गोविन्दोऽह शिवः देहो देवालयः प्रोक्तो जीवो देवस्ताशिवः त्यजेत ज्ञाननिर्माल्यं सोऽहं भावेन पुरजेत। स्वदक्षिणदिग्भागे भूमौ चतुरस्रमण्डलं कृत्वा व्यापकमण्डलाय नमः इति सम्पूज्य प्रक्षालितमाधारं शङ्खन्निधाय ॐ ॐ ॐ इति प्रणवेन जलमापूर्य शङ्खाय नमः चक्राय नमः क्षं नरषी भव क्षम् अमृती भव शङ्खं चन्द्रार्कदैवतं जयवरुणदेवता पृष्ठे प्रजापतिस्तत्र अग्रे गङ्गा सरस्वती पाञ्चजन्यायुग्मे पद्मगर्भाय धीमहि तन्नः शङ्खः प्रचोदयात् पाञ्चजन्यायुग्मे पद्मगर्भाय धीमहि तन्नः शङ्खः प्रचोदयात् पाञ्चजन्यायुग्मे पद्मगर्भाय धीमहि तन्नः शङ्खः प्रचोदयात् शङ्खतीर्थं कलशोदकनिक्षिप्य देवस्य मूर्ध्नस्त्रिः प्रोक्ष्य पूजोपकरणं प्रोक्ष्य आत्मानं प्रोक्ष्य शङ्खमध्यसि दन्तोजं भ्रावितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यायुतं दहेत्। भूदीपदेवीरूपस्त्वं कर्मसाक्षी विघ्नकृत यावत् कर्मसमाप्तिः स्यात् तावत् त्वं सुस्थिरो भव। दीपाधारचन्द्राय नमः महालक्ष्मी नमः षोडशोपचारपूजा समर्पयामि। करिष्यमाण कर्मणः निर्विघ्नेन परिसमाप्त्यर्थं श्रीमहागणपतिप्रसादसिद्ध्यर्थं महागणपतिपूजां करिष्ये। ॐ गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनः शृण्वन्नोतिभिः सीदसादनम्। ॐ भूर्भुवस्वरों श्रीमन्महागणाधीश्वरम् आवाहयामि। आवाहितमहागणाधीश्वराय नमः। ॐ सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विघटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः फालचन्द्राय नमः गजाननाय नमः महागणपतये नमः। द्वादशनामपूजां समर्पयामि। ध्यानं समर्पयामि आवाहनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं समर्पयामि वस्त्रं समर्पयामि उपवीतं समर्पयामि आभरणं समर्पयामि गन्धपुष्पाक्षतान् समर्पयामि धूपमाघ्रापयामि। वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्तमः आघ्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि।
साध्यं प्रवर्तनयुक्तं मन्दिरः योजितं मया दीपं ग्रहाणदेवेन त्रैलोक्यविलापः दीपं दर्शयामि। नैवेद्यार्थे विश्वामित्र ऋषिः गायत्री छन्दसविधा देवता तत्सवितुर्वरेण्यं भर्गो देवश्रीमहे धियो यो नः प्रचोदयात् भव सत्यं त्वर्तेन परिषिञ्चामि महागणपतये नमः। नैवेद्यार्थे इदं कदलीफलं महानैवेद्यं निवेदयामि तत्सदमस्तु अमृतो श्रमसै स्वाहा। ओम प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा दानाय स्वाहा स्वानाय स्वाहा ओम ब्रह्मणे स्वाहा। कृपया प्रेरक्षितां देवदेवतावाणीं समर्पयामि। समर्पित कदलीफलं च महानैवेद्यं विसर्जयामि। तृप्तिरस्तु। नीराजने विनियोगः नीराजनार्थे पुष्पाक्षरां समर्पयामि। सकलाराधनैश्वर्चितमस्तु। ओम क्षेत्रस्याधिपतिं प्रार्थयेत्। ओम क्षेत्रस्य पतिनावयगं हितेन विरजामसि तामश्वं पोषजित्वादरोपणादिरुषे क्षेत्रमानाय नमः। वास्तो अष्पदे प्रतजानि ह्यस्मान् स्वावेशो अनमीवो भवानः यत्त्वैव हे प्रतिदन्दोजुहस्व छन्द एधिद्विपदे चन्दुष्पदे अमीवः वास्तो अष्पदे विश्वारूपाण्याविशं सखा सुषेव एधिनः गणपतिक्षेत्रपाल वास्तोष्पदिभ्यां नमः। प्रार्थयामि नमस्करोमि। ओम हिरण्यगर्भस्तमवर्तनाग्ने भूतस्य नाथपुतरेकासीत् सदाधार पृथिवीन्द्यामुदेवाङ्गस्मै देवाय हविषा विधेम स्वर्णपुष्पदक्षिणां समर्पयामि। ओम सुमुखश्चैकरन्दश्च कपिलो गजगर्णकः लम्बोदरश्च विगणो विघ्नराजो गणाधिपः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः। द्वादशैतानि नामानि पुटे शौर्यारपि विद्यारम्भे विवाहे प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्त्रिजायते। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनौ ध्यायेत् सर्वविघ्नोपशान्तये। ओम स्वस्ति श्री कृष्णकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतपराः कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमवादे जम्बूद्वीपे भारतवर्षे भरतखण्डे महामेरोर्दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहनवर्षे बौद्धावतारे अस्मिन् वर्तमानेन व्यावहारिके प्रभवादि संवत्सराणां मध्ये क्रोधिना ब्रह्मत्सरस्य दक्षिणाजने वर्षऋतौ श्रावणमासे कृष्णपक्षे अद्य द्वितीयायां तिथौ वासरस्तु सौम्यवासरयुक्तायां शुभवार शुभयोग शुभकर्ण शुभतिथि शुभनक्षत्रयुक्तायां एवं गुणविशेषणविशिष्टायां शुभतिथौ मम उपात्तदुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् अनादि अविद्यावासनजा प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु अनेकासु पशुपक्षिमृगादियोनिषु पुनः पुनः अनेकधा जनित्वा केनापि पुण्यकर्मविशेषेण इदानीन्तनमनुष्ये द्विजन्मविशेषं प्राप्तवतोः। मघानक्षत्रे सिंहराशौ जातस्य मुकुन्दाचार्यनामधेयस्य सुमित्रानाम्याः रविराजनामधेयस्य शतविशानक्षत्रे कुम्भराशौ जातस्य सन्दीशप्पनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशौ जातस्य नुसूजानाम्याः श्रीनक्षत्रे मेषराशौ जातायाः श्रीनिवासनामधेयस्य पूर्वाभाद्रानक्षत्रे कुम्भराशौ जातस्य नागेन्द्रनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशौ जातस्य सुनीलनामधेयस्य स्वातिनक्षत्रे तुलाराशौ जातस्य वेङ्कटेशप्पीनामधेयस्य मृगशानक्षत्रे जातस्य बसवराजनागप्प शेरवाडनामधेयस्य आश्लेषानक्षत्रे जातस्य अनिकेतनामधेयस्य पूर्वाषाढानक्षत्रे जातस्य वैभव धनपाल कल्याणीनाम्याः अश्विनक्षत्रे जातायाः नागराज मारुति नागराज माधवीनाम्याः उत्तराषाढानक्षत्रे जातस्य पालखानाम्याः रोहिणीनक्षत्रे जातायाः हेमानाम्याः पुष्यानक्षत्रे जातस्य रविकुमार नामधेयस्य चित्तानक्षत्रे जातस्य अनुसूया मोहन नामधेयस्य अश्विनक्षत्रे जातस्य रवि नामधेयस्य स्वातिनक्षत्रे जातस्य षण्मुख नामधेयस्य रेवतीनक्षत्रे जातस्य आरती पूजार नामधेयस्य पुनर्वसो नक्षत्रे जातस्य प्रदीप नामधेयस्य पूर्वाषाढानक्षत्रे जातस्य संदीप ऐहोळ्ळि नामधेयस्य अश्विनक्षत्रे जातस्य गुरु शशि नामधेयस्य रोहिणीनक्षत्रे जातस्य मानसा केपी नामधेयस्य नाम्न्याः शतभिषानक्षत्रे जातायाः लक्ष्मीदेवम्मा नाम्न्याः संतोष कुमार नामधेयस्य वीणा नाम्न्याः अनिल नामधेयस्य अनिल कुमार नामधेयस्य वैष्णवी नाम्न्याः भरणीनक्षत्रे जातायाः चन्द्रप्प नामधेयस्य रेवतीनक्षत्रे मीनराशौ जातस्य संगमेश नामधेयस्य रेवतीनक्षत्रे मीनराशौ जातस्य राजू नामधेयस्य चित्तानक्षत्रे तुलाराशौ जातस्य
रमेश आचार्यनामधेयस्य चित्तानक्षत्रे तुलाराशोजातस्य ईरण्यहाविननामधेयस्य रेवती नक्षत्रे मीनराशोजातस्य मंजुनाथ भीरावनामधेयस्य मंजुनाथ रामनकट्टेनामधेयस्य कृत्तिका नक्षत्रे जातस्य शिवकुमारनामधेयस्य श्रवणा नक्षत्रे जातस्य पद्मनाजुनामधेयस्य स्वाति नक्षत्रे जातस्य लोचना लक्ष्मी नाम्याः भरणी नक्षत्रे जातायाः लिंगराजनामधेयस्य भरणी नक्षत्रे जातस्य गीता नाम्याः धनिष्ठा नक्षत्रे जातायाः भरतेश कुमार गौडनामधेयस्य उत्तराफल्गुनी नक्षत्रे जातस्य गुरुशांत अय्या हिरेमठनामधेयस्य रेवती नक्षत्रे जातस्य प्रेमानाम्याः मृगशिरा नक्षत्रे जातायाः श्रियानाम्याः स्वर्णानक्षत्रे जातायाः प्रताप कुमार नामधेयस्य रोहिणी नक्षत्रे जातस्य चंद्रशेखर आर माळगी नामधेयस्य रेवती नक्षत्रे जातस्य हालेशप्प नामधेयस्य पुनर्वसु नक्षत्रे जातस्य श्रेया संगमेश अंगडी नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य राजशेखर नामधेयस्य चित्ता नक्षत्रे जातस्य गंगाधर नामधेयस्य धनिष्ठा नक्षत्रे जातस्य सौम्या मल्लप्प कुंडूर नामधेयस्य विशाखा नक्षत्रे जातायाः सतीश आचार्य नामधेयस्य शतभिषा नक्षत्रे जातस्य कीर्ति टीएन नामधेयस्य वृषरा नक्षत्रे जातस्य देवराज नामधेयस्य उत्तराफल्गुनी नक्षत्रे जातस्य सविता केजन नामधेयस्य पुष्या नक्षत्रे जातायाः सुप्रीता शेट्टी नामधेयस्य नाम्याः आर्द्रा नक्षत्रे मिथुनराशौ जातायाः शंकर नाडिगर नामधेयस्य रेवती नक्षत्रे जातस्य कविता मंजुनाथ नामधेयस्य पुनर्वसु नक्षत्रे जातस्य दीपा नाम्याः उत्तराभाद्रा नक्षत्रे जातायाः शुभ नक्षत्रे अनामिका नाम्याः हस्ता नक्षत्रे कन्या राशौ जातस्य बालकृष्ण नामधेयस्य मूला नक्षत्रे धनुराशौ जातस्य वर्षा नाम्याः रोहिणी नक्षत्रे वृषभराशौ जातायाः विनायक शेट्टी नामधेयस्य अश्विनी नक्षत्रे मेषराशौ जातस्य गदि गौतमी ज्योति शैला प्रथम प्रज्व सुमंगल ईश्वर अश्विनी नाम्याः जनिष्ठा नक्षत्रे जातायाः शिशिल कुमार नामधेयस्य श्रवणा नक्षत्रे मकरराशौ जातस्य विनोद नामधेयस्य रोहिणी नक्षत्रे वृषभराशौ जातस्य विजयलक्ष्मी बालराज नामधेयस्य पूर्वाषाढ़ा नक्षत्रे जातस्य वरलक्ष्मी नाम्याः मूला नक्षत्रे धनुराशौ जातस्य साई कुमार नामधेयस्य हस्ता नक्षत्रे कन्या राशौ जातस्य पुष्पा सी नाम्याः हस्ता नक्षत्रे जातायाः मोहन नामधेयस्य पूर्वाफल्गुनी नक्षत्रे जातस्य कुमार नामधेयस्य चित्ता नक्षत्रे जातस्य सिद्धेश नामधेयस्य मघा नक्षत्रे जातस्य अक्षय कामत नामधेयस्य अश्विनी नक्षत्रे जातस्य कृष्णप्प नामधेयस्य आर्द्रा नक्षत्रे जातस्य केशव सुब्राज मेस्त नामधेयस्य पुनर्वसु नक्षत्रे जातस्य राजेश्वरी नाम्याः विशाखा नक्षत्रे जातायाः रमेश नामधेयस्य चित्ता नक्षत्रे जातस्य ज्ञानेश्वरी नाम्याः भरणी नक्षत्रे जातायाः महालक्ष्मी नाम्याः मघा नक्षत्रे जातायाः हेमंत नामधेयस्य अनुराधा नक्षत्रे जातस्य सर्वेषां सहकुटुम्बानां क्षेमस्थैर्यवीर्य अभज आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षाख्य चतुर्वेदफलपुरुषार्थसिद्ध्यर्थं समस्तविध सौभाग्यप्राप्त्यर्थं विशेषतः सर्वेषाम् आस्तिक भक्तमहाजनानां सपुत्रः पुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनवर्गयोश्च जन्माभ्यासात् जन्मप्रभृति एतत्क्षणपर्यन्तं बाल्ये वयसि कौमारे यौवने वार्धकेषु च जाग्रत्स्वप्नसुप्तावस्थासु मनोवाक्काय कर्मेन्द्रिय ज्ञानेन्द्रियव्यापारैः कामक्रोधलोभमोहपदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्महत्यासुरापानस्वर्णस्तेज गुरुतल्पगमन उद्भूतानां समरूपपातकानां निक्षिप्तायाः शरणागतायाः प्रव्राजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रह वृक्षच्छेदधान्यतोऽप्यपदस्तेज शूद्रप्रेष्यत्व अन्तहीनसख्य सुतत्याग दारविक्रय मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्वदिष्टभाषणक्षेत्रहरणादि आततायित्वदोषपरिहारार्थं दत्तापहरण प्रेष्यत्व विघातन परवञ्चन परनिन्दन परधन परदारापहरण मांसादि निषिद्धभक्षणनिमित्तानां गार्हस्थ्य पञ्चमहायज्ञादि अकरणनिमित्तानां महापातकानाम् अतिपातकानाम् उपपातकानां समपातकानां संकलीकरणानां मलिनीकरणानाम् अपात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जाग्रतः सकृत्कृतानाम् अज्ञानतश्च अभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानाम् अपनोदनार्थं
महादेवादीनां प्रसादसिद्ध्यर्थम् आदित्यात्मकश्रीरुद्रप्रसादसिद्ध्यर्थं शरीरे वर्तमानवर्तिष्यमाण समस्तरोगपीठपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसादसिद्ध्यर्थं प्रसादेन करिष्यमाणकर्मणः अतिशयफलसिद्ध्यर्थं परेः कृतक्रियमाण करिष्यमाण सकलमन्त्रतन्त्रयन्त्रौषधविषचूर्णप्रयोग कृत्याजनितसकल उपद्रवशान्त्यर्थम् आध्यात्मिक आदिदैविक आदिभौतिक नवनवजनिततापत्रयनिवृत्त्यर्थं गृहे वसतां विपदां चतुष्पदां च नीरोग्यशतायुष्यसिद्ध्यर्थं पुत्रपौत्रधनधान्यतेजो लक्ष्म्यादि सकलसम्पत्समृद्ध्यर्थम् श्रीबसवेश्वरक्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थम् क्षेत्रे संकल्पित जीर्णोद्धारकार्यः निर्विघ्नेन प्रथमाप्त्यर्थं श्रीबसवेश्वरस्य पूर्णानुग्रह पूर्णप्रसारसिद्ध्यर्थं श्रीपरमेश्वरप्रीत्यर्थम् अतिरुद्रमहाजागमः प्रायश्चित्तमङ्गलशिवाराधनं च अक्षरकोटिजपयज्ञाराधनं कर्म करिष्ये। ओम निर्विघ्नेन प्रथमाप्त्यर्थं गणपति पूजा प्रार्थनं करिष्ये। गणपति प्रार्थनं करिष्ये। ओम भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्जरत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेम देवहितं जदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम शान्तिः शान्तिः शान्तिः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते लंबोदराजीकरन्ताय विघ्ननाशने शिवसुताय श्रीवरदमूर्तये नमः। महागणपतये नमः प्रार्थनां समर्पयामि। ओम नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः स्वस्मिन्नराज ऋषिपते पठितां पतये नमो नमो वभ्रषाय व्याधिरेन्द्रातां पतये नमो नमो हरिकेशाजोपवीतिने पुष्टातां पतये नमो नमो भवस्य हेत्ये जगतां पतये नमो नमो रुद्राजात्नाविदे क्षेत्राणां पतये नमो नमः सूताजाहञ्जाजवनातां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तजे वारिवस्त्राय औषधेतां पतये नमो नमः उच्चैर्घोषाय क्रन्दयदेवतीनां पतये नमो नमः कविताय धावते सत्त्वनां पतये नमः नमः सहमानाय व्याधिराव्याधिनीनां पतये नमो नमः कुकुठाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण ईशु धीमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्यायूनां पतये नमो नमो निकेतवे परिचराजारण्यानां पतये नमो नमः स्रकाविभ्यो जिघागुंसद्भ्यो मुष्टां पतये नमो नमो समर्थो नक्तञ्जरध्वप्रगन्तानां पतये नमो नमः उष्णीषणे गिरिचराय कुलञ्चानां पतये नमो नमः इषुभ्यो दङ्गाविभ्यस्तमो नमो नमः आतन्वादेभ्यः प्रतिदधानेभ्यस्तमो नमो नमः आयच्छद्भ्यो विसृजद्भ्यस्तमो नमो नमो सद्भ्यो विद्यद्भ्यश्च ओ नमो नमः आसीनेभ्यश्च दानेभ्यस्तमो नमो नमः स्वपद्भ्यो जाग्रद्भ्यस्तमो नमो नमः सिद्धद्भ्यो धावद्भ्यस्तमो नमो नमः सभाभ्यस्तभावतिभ्यश्च ओ नमो नमो अश्वेभ्योऽश्वपतिभ्यस्तमो नमः नम आव्याधिनीभ्यो विविध्यन्तेभ्यस्तमो नमो नमः उगणाभ्यस्त्रगम्भृतेभ्यस्तमो नमो नमो क्षेभ्यो वृक्षपतिभ्यस्तमो नमो नमो व्रातेभ्यो व्रातपतिभ्यस्तमो नमो नमो गणेभ्यो गणपतिभ्यस्तमो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च ओ नमो नमो महाभ्याक्षुल्लकेभ्यस्तमो नमो नमो रथिभ्यो रथेभ्यश्च ओ नमो नमो रथेभ्यो रथपतिभ्यस्तमो नमो नमः सेनाभ्यस्सेनानिभ्यस्तमो नमो नमः क्षत्रभ्यः संग्रहेभ्यस्तमो नमो नमस्तक्षभ्यो रथकारेभ्यश्च ओ नमो नमः कुलालेभ्यः कर्मारेभ्यस्तमो नमो नमः श्रीविष्टेभ्यो निषादेभ्यस्तमो नमो नमः ईशकृद्भ्यो धन्वकृद्भ्यस्तमो नमो नमो मृगजुभ्यश्वनिभ्यस्तमो नमो नमः स्वभ्यश्चपतिभ्यस्तमो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शितिविष्टाय च नमो मीषुक्तमाय च शुभने च नमो ह्रस्वाय च स्वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रजाय च शीभ्याय च नमः ऊर्जाय च वस्याय च नमः स्तोत्रस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरदाय च नमो
मध्यावाय चापकल्भाय च नमो जघन्याय च बुद्धिजाय च नमः स्वोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वल्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरूथिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो धृष्णवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च श्रुतिमते च नमस्ते कृष्णे च वेदायुधने च नमः स्वायुधाय च सुधन्वने च नमः स्वच्छाय च वत्साय च नमः काट्याय च दीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः केत्याय च वट्याय च नमो वृष्याय च वृष्याय च नमो मेघ्याय च विद्युत्याय च नमः एभ्याय च रुद्राय च नमो वात्याय च वेष्टियाय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमः साम्राय च रुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हरियसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थाय च मूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च आद्याय च नमः शिष्याय च हेन्याय च नमः श्रीकत्याय च प्रवाह्याय च नम इरण्याय च प्रपथ्याय च नमः किंशलाय च क्षरणाय च नमः कवर्दिने च पुरस्तुते च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ठ्याय च नमः पाकंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय दोर्प्याय च नमः ऊर्व्याय च ऊर्म्याय च नमः पर्ण्याय च पन्नहृद्याय च नमो भगुरवाणाय च विघ्नते च नमः आखिदते च प्रखिदते च नमो वह्किरिकेभ्यो देवानागुंहृदेभ्यो नमो दक्षिणकेभ्यो नमो जिन्मुखेभ्यो नमः आनिर्हतेभ्यो नमः आमीवृत्केभ्यः ॐ शान्ति शान्ति शान्तिः ॐ सहस्राणि सहस्रधा बाहुवोस्तव हेतजः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशोजे रुद्राधिभूम्याम् तेषाकं सहस्रजोदने वधन्वारिर्मसि ॐ भूर्भुवस्वरों साम्ब सदाशिवरुद्राय नमः आवाहयामि आवाहित साम्ब सदाशिवरुद्राय नमः ध्यानं समर्पयामि आवाहनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं करिष्ये ॐ नमो भगवते रुद्राय हरिः ॐ नमस्ते रुद्रमञ्जभ उतो दशभे नमः नमस्ते अस्तु धन्वने बाहुभ्यावतते नमः यात ईशु शिवतमा शिवं बभूवते धनुः शिवाशरव्या जातवतजा नो रुद्रविडय याते रुद्रशिवा तनूरघोरापापकाशिनी तजानस्तनुवासन्तमजाग्रिषन्ताभिजाकषैः यामिषुं करिषन्तः वर्षस्तमे शिवाङ्गिरित्रतां कुरुमाखिकुं सेः पुरुषं जगत् शिवेन वचसा त्वागिरीशाच्छावदामसि यथा नः सर्वमिज्जकरयक्ष्मकं सुमना असत् अध्यबोधदधिभक्ता प्रथमो दैव्योऽभिषक् अहेगश्च सर्वान् जम्भजन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रस्तु मङ्गलः ये ते वागं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशाखं फेड ईमहे असौ यो वसर्पति नीलग्रीवो विरोहितः उदैनं गोपा अदर्शन्नदर्शन्नुदहार्यः उदैनं विश्वाभूतानुदर्ष्टो प्रणयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुरे अथो ये अस्त्रत्वादोहन्तेभ्यो करं नमः प्रमुञ्च धन्वनस्तु बहुचोरार्त्याभ्योर्ज्यां याश्च ते हस्त इषवः पराता भगवो वपा अवतत्यधरुस्त्वगं सहस्राक्षसते शुधे निशीर्यशल्यानां मुखा शिवो न सुवरा भव विद्यन्धरुः कवर्तिनो विशल्यो बाणभागं वृता अनेषं नस्येषव आभुरस्य निषङ्गतिः याते हेतर्मीषुष्टमहस्ते बभूवते धनुः प्रजास्मान् विश्वतस्त्वमजस्वरा परिभुजा नमस्ते अस्त्वायुधाजादातुधाजधृष्टवे उभाभ्यां तते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् मृणक्त्व विश्वतः अथो य इषुधिस्तवारे अस्त्वन्निषेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय
शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशां च वरदे नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां वरदे नमो नमः सुस्मिन्दराय कृषीमते पथीनां वरदे नमो नमो वभ्रजाय दिव्याधिरेन्नानां वरदे नमो नमो हरिकेशायोपवीतिने पुष्टानां वरदे नमो नमो भवस्य हेत्यै जगदां वरदे नमो नमो रुद्राजात्माविने क्षेत्राणां वरदे नमो नमः सूतायाहं पतजे नमो नमो रोहिताय स्थपतजे वृक्षाणां प्रदे नमो नमो मन्त्रिणे वाणिराजकक्षाणां प्रदे नमो नमो भवन्तजे वारिवस्कृतायूषधीनां प्रदे नमो नम उच्चैर्घोषाय क्रन्दजते वृत्तीनां पतजे नमो नमः कृष्णवीताय धावते सत्त्वनां पतजे नमः नमः सहमानाय निर्व्याधिनीनां पतजे नमो नमः ककुभाय निषङ्गिणे स्तेनानां प्रदे नमो नमो निषङ्गिण इषुदिमते तस्कराणां प्रदे नमो नमो वञ्चते परिवञ्चते स्ताजूनां प्रदे नमो नमो निचेरवे परिचराजारण्यानां प्रदे नमो नमः श्रिकाविभ्यो जिघागं सद्भ्यो मुष्कदां प्रदे नमो नमो सिमद्भ्यो नक्तञ्जरद्भ्य प्रगन्तानां प्रदे नमो नमः उष्णीषिडे गिरिचराजकुलुञ्चानां प्रदे नमो नमः इषुमद्भ्यो तन्वाविभ्यस्तवो नमो नमः आतन्दानेभ्यः प्रतिदधानेभ्यस्तवो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यभ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च दानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धामद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युत्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिभिविष्टाय च नमो मीढुष्टमाय च शुभते च नमो अक्षस्वाय च वामनाय च नमो बृहते च वर्षीयुते च नमो वृद्धाय च संवृद्धने च नमो अग्रियाय च प्रथमाय च नमः आशवेताजनाय च नमः शीघ्रियाय च श्रीभ्याय च नमः ऊर्व्याय च वस्पन्द्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च प्रदाय च नमो मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुद्धियाय च नमः स्वोभ्याय च प्रतिश्रियाय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च सावधान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आश्वेनाय च आश्रथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिम्बिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो धष्टवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च श्रुतिमते च नमस्तेक्ष्णे च वेदायुधने च नमः स्वायुधाय च सुधन्वने च नमः स्तुत्याय च पथ्याय च नमः कात्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वत्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः एध्रजाय च रुत्याय च नमो वात्याय च रेष्मिजाय च नमो वास्तव्याय च वास्तुवाय च नमः स्तोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे विधाय च दूरे विधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय च नमः शम्भवे च मजोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रकरणाय चोत्तरणाय च नमः आतार्याय च आद्याय च नमः शुक्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः किंशाय च क्षरणाय च नमः कवर्धने च पुलस्तते च नमो गोष्ठ्याय च गृह्याय च नमस्तस्याय च गेष्ट्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ठाय च नमः पागं सुव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्ण्याय च पर्णसत्याय च नमोपगुरमाणाय चाभिघ्नते च नमः आखिदते च प्रक्षिदते च नमो वह्किलिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्नकेभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्दीललोहिता येषां पुरुषाणाम् येषां पशूनाम् आभैर्मा रोमो येषां किञ्चनावत याते रुद्रशिवा तनो शिवा विश्वाह भेषति शिवा रुद्रस्य भेषति तदा नो प्रतीवते
इमागं रुद्राय तपसे कपर्दिने क्षरद्वीराय प्रभरामहे पतिं यथा नश्यमसद्विपदे पुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रो तनो वयस्कृतक्षरद्वीराय नमसा विधेमते यच्छन्दयो समरुणायुधेमतातश्यामतवरप्रश्नेतौ मानो भहान्तवतमानो अर्घटं मानोत्सन्दवतमानोत्तरम् मानो वधे परं लोकमादरं मानस्तोकेतनदेवानादिमानोतोषमानश्रेषरेतः वेदान्मानोरुद्रभावधे आरात्य गोभ्योभध्ये चतुर्वेदाय इन्दवस्तेते अस्तु सक्षातनो अभिजनोक्षसातनश्रमदत्तवरहाः सुभिष्टुरङ्गर्तोदन्यपादं जगन्नभीमरुपहत्तवग्रं विराजपुत्रेण द्रष्टवादो अनन्तस्मिलवन्तसेनाः हरिणोरत्तस्य हेतरभ्रमत्रेणोः अवस्थितान् भगवद्गोत्तमस्मरेभ्यस्तोताय प्रदानवद नीरुत्तमशिवतमशिवोस्वराव परमे वक्षणादिसंसारकृत्संवसार आदरविनान्निभ्यदादहि श्रीगिरिरविलोहितनमस्ते स्वभगवः आस्ते सहस्रं शेतकोऽन्यपस्मन्निलबन्धुताः सहस्राणि सहस्रधा वासुभोस्तवशोदकः दासाभीषाणोरिवस्वराचीनावसाकृति सहस्राणि सहस्रशोचे रुद्राधिभूम्याम् येषाकं सहस्रयोजने वधन्वारिन्मसि अस्मिन्महत्यर्णवेऽन्तरिक्षे भवाधि नीलग्रीवाश्रिकण्ठा सर्वाधः क्षमातराः नीलग्रीवाश्रिकण्ठादिवगं रुद्रा उपश्रिताः ये वृक्षेषु उत्पञ्जरा नीलग्रीवाभिलोहिताः ये भूतानामधिपदो विशिखासक्तवर्तिनः ये अन्येषु विद्यन्ति पात्रेषु कृतोजनान् ये पथाम्बतिरक्षरैलवृदाजुविदः ये तीर्थानि प्रतरन्ति शकावन्तो निषङ्गिणः य एतावन्तश्च भूयागं सच्चदिशो रुद्राविरस्थिरे तेषागं सहस्रयोजने वसन्वारिर्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिविये सामन्मातो वर्षविषवस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेचेर्दशोदीचेर्दशोर्ध्वास्तेभ्यो नमस्ते नो लयन्तेजं विष्णोजस्तनोद्वेष्टितं ओजम्भेरधामि हर नमः पार्वतीपतये हर हर महादेव त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् एते सहस्रमजुतं पाता मृत्यो मृत्याय हन्तवे तान् यज्ञस्य मायजा सर्वानम यजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युन्मे पाहि प्राणानां ग्रन्थिरसे रुद्रो मा विशान्तकः येनान्नेनाप्याजस्व सदाशिवो महाभिषेकस्नानं समर्पयामि युवं वस्त्राणि पीवसावसाथे जवोरच्छिद्रामन्दवोर्गाः अवातिरतमृतान् विश्वा आरुतेन मित्रावरुणाश्रेथे वस्त्रयुग्मनुप्यामि यज्ञोपवीतं परमं पवित्रं प्रतापतेर्यत्सहरं पुरस्तात् आयुष्यमग्नं वतं शर्भं यज्ञोपवीतं परमस्तुतेरः यज्ञोपवीतार्थे पुष्पाक्षतां समर्पयामि गन्धद्वारान्दुरादृशान् नित्यपुष्टां गृहिणीम् ईश्वरीकं सर्वभूतानान्तामिहोपयश्यं गन्धान् धारयामि अर्चत प्रार्चत प्रजमेधासोऽर्चनार्चन्दपुत्रका उदपूर्णधिष्णुर्चत अक्षतान् समर्पयामि आजनेते पुरारोहं पुष्पणेः तदाश्च पुण्डरीकाणि रुद्रस्य गृहा इमे पुष्पाणि तदमर्पयामि मम पूजां करिष्ये ॐ वामाजीर्मा ज्येष्ठाजीर्मा रौद्री नमः काली नमः कलविकलनी नमः बलविकलनी नमः बलप्रवथन्नी नमः मनोन्मन्नी नमः नवशक्तिपूजां समर्पयामि ॐ नमो भगवते सर्वभूतात्मने सकलगुणशक्तियुक्ताय योगाय योगपद्मपीठात्मने नमः सुवर्णपीठं कल्पयामि स्वात्मसमस्तवजं शुद्धं त्वामद्य परमेश्वर अरण्याविवाहव्याशं मूर्त्या भावाहयाम्यहम् ॐ भूर्भुवस्वरों सशक्तिसाङ्गसायुधवाहन सपरिवार सर्वालंकार भूषित श्री सांब सदाशिवोत्परेरवं भूर्भुवस्वरों आवाहयामि आवाहितो भव समस्थापितो भव सन्निहितो भव सन्निरुद्धो भव अवगुण्ठितो भव अमृतीक्ष्णो भव व्याप्तो भव प्रसन्नवरदो भव क्षमस्वासान्निध्यं गुरु ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् इदमर्घ्यमिदमर्घ्यं वामदेवऋषि पङ्क्तिश्छन्दः सदाशिवरुद्रो देवता बिभ्रद्दोर्भिकुठारं मृगवभजवरो सुप्रसन्नो महेशः नानालङ्कारदीप्तं सरसिजनिलयो व्याघ्रजन्मात्तवासाः ध्येयो मुक्तापरागामृतरसकलिता त्रिप्रभः पञ्चवक्त्रः त्र्यक्षः कोटिरकोटिघटितभुवनरोच्चष्कलोत्तुङ्गमौलिः
लं पृथिव्यात्मनेर्मा गन्धमुप्यामि आकाशात्मनेर्मा पुष्पमुप्यामि वायुवात्मनेर्मा धूपमुप्यामि क्षममृतात्मनेर्मा नैवेद्यमुप्यामि संसोपात्मनेर्मा ताम्बूलं समर्पयामि गन्धार्पितोपचारितं पूज्य सकलाराधनैः स्वस्तमस्तु द्वादशनापूजां करिष्ये ॐ महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासरे नमः कामाङ्कनाशनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः द्वादशनापूजां समर्पयामि महागणाधीश्वराय नमः श्रीसाम्बसदाशिवरुद्राय नमः ध्यानं समर्पयामि आवाहनं समर्पयामि वाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं समर्पयामि वस्त्रं समर्पयामि उपवेदं समर्पयामि आवरणं समर्पयामि गन्धपुष्पाक्षतां समर्पयामि धूपमाघ्रापयामि वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्तमः आघ्रेयस्रवरेवादां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि साध्यं प्रवर्तनयुक्तं मन्दिरः योजितं मया दीपं ग्रहाणदेवेशालोक्यतिरापः दीपं दर्शयामि नैवेद्यार्थे ओम विश्वामित्र ऋषिः गायत्री छिन्नस्विता देवता तत्सवितुर्वरेण्यं भर्गो देवश्रीमिहि धियो यो नः प्रचोदयात् ठम् अमृती भव सत्यं त्वर्तेन परिषिञ्चामि साम्ब सदाशिवरुद्राय नमः महागणाधीश्वराय नमः नैवेद्यार्थेदं नालिकेरखण्डं च कदलीफलं च महानैवेद्यं निवेदयामि तत्सदमृतमस्तु अमृतोपस्रमसि स्वाहा ॐ प्राणाय स्वाहा अपानाय स्वाहा ॐ ज्ञानाय स्वाहा ॐ दानाय स्वाहा ॐ समानाय स्वाहा ओम ब्रह्मणे स्वाहा कृपया परिरक्षिता मध्ये मध्ये अमृतपानीयं समर्पयामि साम्ब सदाशिवरुद्राय नमः महागणाधीश्वराय नमः समर्पितनालिकेरखण्डं च कदलीफलं च महानैवेद्यं विसर्जयामि तृप्तिरस्तु अधिकपुण्यफलप्राप्त्यर्थे वेदोक्तकर्पूरमङ्गलनीराजने विनियोगः ॐ ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम् आशास्ते विन्द्रमानोऽसौ राष्ट्रारास्ते यादवनस्यामाशास्ते उत्तरान्ते वर्त्यामाशास्ते योलोहमाशास्ते उत्तमाशास्ते ध्रुवेन साम्ब सदाशिवमूर्तये नमः महागणाधीश्वराय नमः वेदोक्तकर्पूरमङ्गलनीराजनं दर्शयामि रक्षां धारयामि ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीरसादरं श्रीविघ्नेश्वराय नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः यो वेदादो स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रगतिरेरस्य जः परः स महेश्वरः मन्त्रपुष्पाञ्जलिं समर्पयामि यानि कानि च पापानि सम्मान्तर्गतानि च तानि तानि विनश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्मात्मं पापात्मा पापसम्भवः त्राहि मां कृपया देव शरणागतवत्सल प्रदक्षिणनमस्कारादि सर्वोपचारपूजा समर्पयामि पश्चात् प्रसन्नपूजां करिष्ये ॐ महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासने नमः कामाङ्कनाशनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः
शिवाय नमः प्रसन्नपूजां समर्पयामि प्रसन्नार्घ्यं समर्पयामि सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः फालचन्द्राय नमः गजाननाय नमः महागणपतये नमः प्रसन्नपूजां समर्पयामि प्रसन्नार्घ्यं समर्पयामि यस्य स्मृत्यादनामोक्त्या पूजायज्ञक्रियादिषु न्यूनं सम्पूर्णदान्याथित्यो वन्दे तमच्युतम् इतः पूर्वं प्राणबुद्धिदेहधर्माधिकारतः जाग्रत्स्वप्नहुत्यवस्थासु मनसा वाचा कर्मणास्ताभ्यां पद्भ्यामुदरेण हिष्णा यत्स्मृतं यत्कृतं यद्दत्तं यदुक्तं यदाचरितं तत्सर्वं ब्रह्मार्पणं भवतु। अनेन मङ्गलशिवाराधनकर्मणा श्रीपरमेश्वरः प्रीयतां तत्सद्ब्रह्मार्पणमस्तु। स्वस्ति श्रद्धां मेधां यशः प्रज्ञां विद्यां बुद्धिं श्रियं बलम् आयुष्यं देहमारोग्यं देहि मे परमेश्वरा। ओम इडादेवहोर्मनुर्यज्ञनेर्बृहस्पतिरुक्थामदानिषं सृषद्विश्वे देवासु उक्तवाचः पृथिवीमा धर्मामाहिकं शैर्मधुमनिष्ये मधुजनिष्ये मधुभक्ष्यामि मधुपदिष्यामि मधुमतीं देवेभ्यो वाच बुद्ध्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरो नु वदन्तु। ओम शान्तिः शान्तिः शान्तिः। हरिः ओम।